सामान्यतः वयं सर्वे वदामः संस्कृतभाषा सर्वासां भाषाणां जननी अस्ति। किम् इदं वाक्यम् अर्धसत्यम् उत पूर्णसत्यम्? तर्हि आधुनिकभाषाशास्त्रस्य अभ्यासकैः अनुसन्धानेन अभ्यासेन च इदं प्रस्थापितं यत् इदं वाक्यं न पूर्णसत्यम्। अतः विषयोऽयं किञ्चित् विवादास्पदः। अस्तु, अद्यतनस्य चर्चायाः अयं विषयः नास्ति एव, किन्तु वाक्येन अनेन अथवा एतानि वाक्यानि यानि वर्तन्ते तेन मम मनसि एकः प्रश्नः उद्भवति। किं कुतः एतानि वाक्यानि जनमानसे दृढानि अभवन्? किं तस्य कारणं स्यात्? किं भवेत् तस्य कारणं? तर्हि अस्य कारणं कदाचित् एवं भवितुम् अर्हति यत् संस्कृतभाषायां बहूनि शास्त्राणि वर्तन्ते। संस्कृतभाषायाः बहूनि अङ्गानि वर्तन्ते। अतः अद्यतनस्य साक्षात्कारस्य कृते संस्कृतभाषायाः आधुनिकशास्त्रैः सह कः सम्बन्धः तत्र किञ्चित् वक्तुम् इच्छामि। अतः अद्य भारतीयसङ्गीतशास्त्रम् एवञ्च संस्कृतभाषा तत्साहित्यञ्च इति विषयेऽस्मिन् किञ्चित् वक्तुकामा। नमो नमः। अहं डॉक्टर स्वरजा साळस्कर् एकेन बहुधा श्रुतेन मङ्गलाचरणेन करोमि। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैः स्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तन्न विदुःसुरासुरगणा देवाय तस्मै नमः। श्लोकोऽयं बहुधा श्रुतः, किन्तु इदानीं किं द्रष्टव्यम्? अत्र बहवः शब्दाः सन्ति। के ते शब्दाः अत्र द्रष्टुं शक्नुमः? दिव्यैः स्तवैः स्तुन्वन्ति, वेदैः साङ्गपदक्रमोपनिषदैः सामगाः गायन्ति इत्यादयः। वयं सर्वे शृण्मः यत् सङ्गीतस्य उत्पत्तिः वेदे अजायत। कस्मिन् वेदे तर्हि? तर्हि एते शब्दाः सन्ति ये वदन्ति सामवेदे सङ्गीतस्य उत्पत्तिः जायते। कुतः? सामन् शब्दस्य अर्थः एव गेयमन्त्राः। एतेषां मन्त्राणां पठनकर्तारः सामगाः संज्ञकाः। अतः श्लोके प्राप्यते सामगाः गायन्ति इति। तर्हि द्वाभ्यां संज्ञाभ्यां गायनम् एवञ्च सङ्गीतम् एतयोः सम्बन्धः स्पष्टः अभूत्। तत्काले नाम तस्मिन् काले यत् सामगानम् अभविष्यत् तत्कृते स्वराणाम् उपयोगाः विद्वांसः अकुर्वन्। ते स्वराः यमसंज्ञकाः नाम यमसंज्ञया प्रचलिताः आसन्। एते यमाः त्रयः आसन्। के ते? उदात्तः, अनुदात्तः, स्वरितश्च। कालौघे किम् अभूत्? सामगानं चतुर्णां स्वराणाम् अभूत्। तत्पश्चात् पञ्चस्वराणाम्, अन्तिमतः सप्तस्वराणाम् आसीत्। प्रथमतः यैः त्रिभिः स्वरैः सामगानम् अभूत् तत्तु अवरोही स्वरैः सह एव आसीत्। तत्पश्चात् नाम यैः अवरोही स्वरैः आसीत् ते स्वराः ग, रे, स इति संज्ञकाः आसन्। तेषां नामानि अपि प्रथम, द्वितीय, तृतीयम् इति दत्तानि। तत्पश्चात् नि इति स्वरः प्राप्स्यत। तस्य नामाभिधानं चतुर्थ इति कृतम्। एतेषाम् अत्र पश्यतु, एतेषां स्वराणां नामानि सङ्ख्यात्मकानि आसन्। एतत्पश्चात् ये स्वराः प्राप्ताः तेषां नामानि वर्णात्मकानि स्थापितानि अत्र इदम् अवधेयम्। यथा गन्धारस्य उपरितनः स्वरः यः प्राप्तः तस्य नाम तैः कृष्टः इति दत्तम्। तथा च निषादात् अधस्तनः यः स्वरः प्राप्तः तस्य नाम अतिस्वारः अथवा अतिस्वार्यः इति स्थापितम्, यस्य अर्थः आसीत् ध्वननस्य अन्तिममर्यादा। सामवेदस्य पश्चात् या नारदपरिव्राजक उपनिषद् वर्तते तत्र सप्तानां स्वराणाम् उल्लेखः अस्ति, नाम तत्र नामोल्लेखः प्राप्यते। पुराणेष्वपि सङ्गीतस्य उत्पत्तिविषये बहवः कथाः सन्ति। नाम एकं वदामि, सङ्गीतं भगवान् शिवः
सरस्वत्यै दत्तवान्। सा नारदाय दत्तवती। अग्रे नारदेन इदं सङ्गीतं गन्धर्व किन्नर अप्सरायै दत्तं। नाम वयं सर्वे जानीमः गन्धर्वाः नाम गानकर्तारः, किन्नराः नाम तालवादकाः, अप्सराः तु नर्तिका। अत एव उच्यते खलु गीतं वाद्यं नृत्यं त्रयं सङ्गीतमुच्यते इति। तर्हि सङ्गीतस्य उत्पत्तिविषये इदं सर्वम् अस्माभिः दृष्टं। नाम इदानीं किं द्रष्टव्यं, संस्कृतसाहित्ये अथवा संस्कृतग्रन्थे, न साहित्ये, संस्कृतग्रन्थैः सह कथं सङ्गीतशास्त्रस्य विकासः अभवत् तत्र किञ्चित् पश्यामः। सङ्गीतक्षेत्रे, नाट्यक्षेत्रे, अभिनयक्षेत्रे यस्य महत्त्वपूर्णं स्थानं विद्यते सः ग्रन्थः अस्माभिः ज्ञायते एव। सः ग्रन्थः अस्ति भरतमुनिरचितं नाट्यशास्त्रम्। 4थे शतके अस्य स्थानं विद्यते, यस्मिन् भरतमुनिना रङ्गमञ्चः, अभिनेता, अभिनयः, नृत्यगीतवाद्यविषये विस्तृता चर्चा कृता। भरतमुनेः पश्चात् मतङ्गनाम्ना ऋषिभिः बृहद्देशी नामकः ग्रन्थः रचितः। ग्रन्थेन अनेन गान्धर्वसङ्गीतं तथा च देशीसङ्गीतम् एतयोः मध्यस्थरूपेण कार्यं कृतं। 12 मूर्छनापद्धतिः अनेन ग्रन्थेन एव स्थापिता। अत्र मूर्छना इत्यस्य व्याख्या अपि वर्तते। 11 शतके सरस्वती हृदयालङ्कारः नान्यदेवेन लिखितः। भरतसङ्गीते लिखितम् इदं प्रथमं विस्तृतभाष्यमासीत्। सौराष्ट्रनरेशेन हरिपालेन सङ्गीतसुधाकरः रचितः, यस्मिन् ग्रन्थे 17 रागाणां वर्णनं प्राप्यते। 15 शतके कर्नाटकसङ्गीतस्य शास्त्रीयग्रन्थस्य रचना अस्ति स्वरमेलकलानिधिः। ग्रन्थस्य रचना कृता रामामात्येन। तर्हि संस्कृतग्रन्थाः नाम सङ्गीतशास्त्रस्य विकासः एतैः ग्रन्थैः सह वयं द्रष्टुं शक्नुमः। इदानीं किं पश्यामः, संस्कृतसाहित्ये, अभिजातसाहित्ये कथं सङ्गीतस्य सन्दर्भाः लभ्यन्ते तद्वयम् इदानीं पश्यामः। प्राचीनकालादारभ्यैव वायुवाद्यानां सन्दर्भाः संस्कृतसाहित्ये बहवः लभ्यन्ते। गुम्फायां वह्यमानाः पवनाः एवञ्च वंशवाद्यस्य नाम वेणुवाद्यस्य पुरातनो सम्बन्धो दृश्यते। सङ्गीतस्य या प्राचीना अवस्था, तस्याम् अवस्थायां वेणुवाद्यस्य बेस् अथवा आधाररूपेण उपयोगः कृतः इति दृश्यते। कालान्तरेण इदमेव कार्यं तन्तुवाद्यैः कृतं, तत् अस्माभिः ज्ञायते एव। तानपुरा इत्यादीनि वाद्यानि तत्र वर्तन्ते। वेणोस्वरः बेस् नाम स्वरच्युतार्थं कथम् उपयुनक्ति इत्येतेषु सन्दर्भेषु कुमारसम्भवेऽपि श्लोकोऽयं प्राप्यते। अत्र द्रष्टुं शक्नुमः, किन्नराणां तानप्रदायित्वमिवोपगन्तुम् अत्र अयं सन्दर्भः लभ्यते। रघुवंशेऽपि एवं वर्णनं प्राप्यते। वंशकृत्यं शब्दस्य उपयोगः तत्र कृतः, कूजद्भिरापादितवंशकृत्यम् इति। अर्थात् वेणोः किं मुख्यं कार्यमासीत् प्रथमतः, तर्हि गायकेभ्यः आधारस्वरप्रदानम् इति वेणोः मुख्यं कार्यमासीत्। बाणभट्टस्य कादम्बर्यामपि 2 किन्नरौ वेणुवादनं कृत्वा तानप्रदानं कुरुतः इति वर्णनं प्राप्यते। अत्र रोचकं यदस्ति, या वेणुः नाम वेणुवाद्यं प्राचीनकाले आधारस्वररूपेणैव आसीत्, तद्वाद्यम् इदानीं स्वतन्त्ररूपेण अपि विकसितम्। एकलवादनम् अपि नाम सोलो इन्स्ट्रुमेण्ट् अपि तस्य जातम्। अत्र एकं महत्त्वपूर्णं बिन्दुं पश्यामः। कादम्बर्यां यत् मया उक्तं 2 किन्नरौ वादयतः इति सन्दर्भः प्राप्यते। नाम 2 स्वराभ्याम् अथवा 2 वेणुभ्याम् आधारस्वरप्रदानं प्रचलति स्म, अत्र अवधेयम्। अग्रे गत्वा वयं पश्यामः, उत्तरभारतीयगानपद्धत्यां
द्वे तन्तुवाद्ये नाम तम्बोरा वाद्यं यदस्ति तत्र स्वीकरणस्य प्रारम्भः अभूत् तस्य बीजं कदाचित् इदमेव स्यात्। एतस्मादेव द्वाभ्यां तम्बोरा यत् वाद्यमस्ति ताभ्यां द्विवादनस्वीकरणस्य प्रारम्भः स्यात् इति मे मतिः। तत्पश्चात् वीणावाद्यस्य चर्चां कुर्मः। तन्तुवाद्यानाम् अनेके सन्दर्भाः संस्कृतसाहित्ये लभ्यन्ते, किन्तु स्मरणे स्थीयमानः प्रसङ्गः तु अलकानगर्याम् उपवेष्टा यक्षपत्नी। यक्षः वियोगवर्णनप्रसङ्गे अङ्के वीणां स्वीकृत्य उपविष्टां मम पत्नीं त्वं पश्यसि इति वदन् किं वदति? उत्सङ्गे वा मलिलवसने सौम्य निक्षिप्य वीणाम्। अत्र एकं ज्ञातव्यं, सः किं वदति? मूर्छनां विस्मरन्ति, नाम नयनात् पतितैः सलिलैः वीणायाः मूर्छना भग्ना भवति। नाम प्राचीनकाले वीणायाः कीदृशं रूपमासीत्? तर्हि निश्चितमेलस्वरूपं तत्र किमपि दृश्यते। तर्हि निश्चितमेलस्वरूपं न दृश्यते नाम आङ्ग्लभाषायां पश्यामश्चेत् वीणा ओपन् स्ट्रिङ्ग्ड् इन्स्ट्रुमेण्ट् आसीत्। रचना कीदृशा? यदा नूतनरागः गीयते तदा मेलः अथवा सा मूर्छना सारणिः वक्तुं शक्यते, तद् परिवर्तनं तस्य करणीयं शक्यम्। एवं प्रकारेण वीणायाः रचना आसीत् इति वक्तुं शक्यते। एवं प्रकारेण तालवाद्यानामपि बहवः सन्दर्भाः लभ्यन्ते। कालिदासरचितेषु काव्येषु अनेके प्रसङ्गाः तालवाद्यानां लभ्यन्ते। यथा महाकालपूजासमये वयं पश्यामः कुर्वन् सन्ध्या बलिपटहताम् इत्यस्य सन्दर्भः सर्वश्रुतः एव, किन्तु अत्रापि एकम् अवधेयं। पश्यतु, सङ्गीतरत्नाकरे पटहः द्विविधात्मकः इति उक्तम्। पटहः शिवस्य पञ्चमुखात् निर्मितः इति पटहस्य उत्पत्तिः उद्धृता। कदाचित् इदमेव मनसि निधाय कालिदासेन महाकालस्य पूजासमये किम् उल्लेखः कृतः? सङ्गीतार्थो ननु पशुपतेस्तत्र भावी समग्रः निर्हादिते मुरज इव चेत् कन्दरेषु ध्वनिः स्यात् इति उक्तम्। तर्हि साक्षात् महाकालस्य पूजासमये पटहस्य एव कुतः निर्देशः? तर्हि इदं सर्वं मनसि निधाय एव कालिदासेन कृतम् इति मे मतिः। मेघदूतेऽपि यत् इदानीम् उक्तं सङ्गीतार्थो ननु पशुपतेस्तत्र भावी समग्रः नाम किं? सङ्गीतार्थः नाम गीतचमू अथवा गायनचमू, यस्मिन् एकः गायकः भवति, एकः वीणावादकः अस्ति। एतेषु किन्नरः अपि सन्ति, एवञ्च स्त्रीणामपि तत्र साहाय्यं भवितुमर्हति। एते सन्दर्भाः साहित्ये लभ्यन्ते। तु अत्युच्चः एव, किन्तु सङ्गीतविषयकं यत् शास्त्रीयज्ञानं तत् आप्तुम् अपि एते अतिसमर्थाः सन्ति इति मे मतिः। एवं प्रकारेण मृदङ्गस्य एकलवादनम् अपि शुष्कः अथवा शुष्कम् इति नाम्ना ज्ञायते स्म। गायनार्थं यदा मृदङ्गस्य साहाय्यम् अभूत् तदा तस्य कृते गीतानुगः इति संज्ञा आसीत्। यथा रघुवंशेऽपि अत्र द्रष्टुं शक्नुमः, तीरस्थली बर्हिभिः उत्कलापैः श्रोत्रेषु सम्मूर्च्छति रक्तमासां गीतानुगं वारि मृदङ्गवाद्यम् इति उक्तम्। तर्हि कालिदासस्य काव्ये सङ्गीतविषयकं शास्त्रीयज्ञानस्य ये सन्दर्भाः ते बहवः सन्ति इति द्रष्टुं शक्यते। तथैव एकः शब्दः आगच्छति वर्णः इति। तर्हि कुमारसम्भवे वर्णशब्दस्य प्रयोगः किन्नराभ्यां या शिवस्तुतिः कृता अथवा गीता तदर्थं प्रयुक्तः। शाकुन्तलेऽपि कलाविशुद्धायाः गीतेः स्वरसंयोगः श्रूयते, पञ्चमे अङ्के लभ्यते। जाने तत्र भवति हंसपदिका वर्णपरिचयं करोतीति इति उक्तम्। कलाक्षेत्रे वर्णशब्दस्य विभिन्नाः अर्थाः सन्ति इति दृश्यते। यतोहि वर्णः नाम चतुर्धा विभक्तानि गीतानि।
यत्र स्थायी गीतं भवति, आरोही गीतं भवति, अवरोही गीतं भवति, एवञ्च सञ्चारी गीतम् अपि। नाम एतानि गीतानि अथवा एतेषां या गानक्रिया नाम वर्णः, नाम स्वरसंयोगः, वर्णपरिचयः, एते शब्दाः सन्ति। तर्हि एते शब्दाः विभिन्नान् अर्थान् बोधयितुं प्रभवन्ति। कालिदासेनापि प्रयुक्तेन प्रत्येकेन शब्देन सङ्गीतशास्त्रस्य नैके सन्दर्भाः प्राप्यन्ते। एवं प्रकारेण सङ्गीतशास्त्रं संस्कृतेनैव विकसितम् इत्यर्थम् अथवा इति वक्तुं बहवः सन्दर्भाः अस्मत्समीपे वर्तन्ते। कथनार्थम् अनेके बिन्दवः सन्ति। यथा गीतस्य, साक्षात् गीतस्य अथवा गायनकलायाः ये महत्त्वपूर्णाः विषयाः यथा रागः, स्वरः इत्येतेषामपि बहवः सन्दर्भाः, बहवः उल्लेखाः संस्कृतसाहित्ये कथम् एवञ्च कियन्ताः सन्दर्भेण प्राप्यन्ते एतद्विषये कथनार्थं बहवः विषयाः सन्ति, बहवः बिन्दवः सन्ति। किन्तु अग्रिमे दिनाङ्के अथवा आगामी व्याख्याने एते बिन्दवः पश्यामः। तावत्पर्यन्तम् अस्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। नमो नमः।